सहसा संवत्सरः संवत्सरमेवावरुन्धे मौञ्जे भवति ऊर्ग्वै मुञ्जाः ऊर्जमेवावरुन्धे चित्रानक्षत्रं भवति चित्रं वा एतत्कर्म यदश्वमेधः समृद्धै ऋतन्त्वा सत्येन परिषिञ्चामीति सायं परिषिञ्चति सत्यन्त्वर्तेन परिषिञ्चामीति प्रातः अग्निर्वा ऋतम् असावादित्यः सत्यम् अग्निमेव तदादित्येन सायं परिषिञ्चति अग्निनादित्यं प्रातः सह यावदहोरात्रे भवतः तावदस्य लोकस्य नार्तिर्नरिष्टिः नान्तो न पर्यन्तोऽस्ति यस्यैवं विदुषोऽग्निहोत्रं जुह्वति यौचैन देवं वेद सोमो वा एतस्य राज्यमादत्ते यो राजा संराज्यो वासो मे न यजते देवसुवामेतानि हविगुंसि भवन्ति एतावन्तो वै देवानागुं सवाः त एवास्मै सवान् प्रयच्छन्ति त एनं पुनः सुवन्ते राज्याय देवसु राजा भवति ओम योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद असो वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपद आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपद आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेद आयतनवान् भवति आपो वै नक्षत्राणाम् आयतनम् यो एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् यः संवत्सरस्यायतनं वेद आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति जातवेदसे सुनवामसोममराति यतो निदहाति वेदः स नः परुशरति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्योऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवातोकायतनगायशंयोः विश्वाणि नो दुर्गः जातवेदः सिन्धुन्दनावादुरितातिपरिषि
अग्ने त्रिवन्मनसा गृहाणोऽस्माकं बोध्यविता तनूना पृतनाजितकुं सहमानमुग्रमग्निगुं हुवेम परमात्सधस्तात् क्षामद्देवोऽतिदुरितात्यग्निः प्रत्नोषिकमीड्योध्वरेषु सनाच्च होता नव्यश्च तत्सि स्वाञ्चाग्ने तनवं विप्रगस्वास्मभ्यं च सौभगमागजस्व त्वमेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीन् लोकैहमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् देवीं वाचमजनयन्त देवाः तां विश्वरूपः पशवो वदन्ति सा नो मन्द्रेशमोर्जन्दुहान धेनुर्वागस्मानुपसुष्टुदयितु यद्वाग्वदन्ति विचेतनानि राष्ट्रे देवानान्निशसादमन्द्र चतस्र ऊर्जन्दुदुहेपयागुंसि क्वस्विरस्य परमञ्जगाम गौरी विमाय सलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवशी सहस्राक्षर परमेभ्यो मन् सप्तमिवदित उना पुनन्तो यत्र धीरामनसा वाचमक्रत अत्रासखाय सख्यानि जानते भद्रेशान् लक्ष्मीर्निहिताधिवाचि प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः पर्याप्य अनन्तराय सर्वस्तोमोतिरात्र उत्तममहर्भवति सर्वस्याप्यै सर्वमेव तेनाप्नोति सर्वं जगति यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः లోపలికి వెళ్ళిపోండి హాయి శ్రీవాక్వాదినివాణి భారతి సదాం శ్రేయ ప్రదేశారథే చంద్రాశే వరదే చతుర్భుజయుధే చక్రాంఘ్రాడ్వాహనే పాశాబ్జాంగుచకిరసారసలసత్పాణి జ్వలే సాదరం శ్రీమత్శృంగపురి విహార శిఖే ఋగ్వేదమాకర్ణయ ఋగ్వేదపారాయణ ओम श्री गुरुभ्यो नमः हरिः ओम प्रणो देवी सरस्वती वाजेभिर्वाजिनीवते धीनामवित्र्यवतु सरत्तं रत्नं मर्त्याः मर्त्यो वसु वसु विश्वं तोकं तोकमुत उदत्पना पनेतित्पना अच्छा गच्छति गच्छत्यस्त्रतः अस्त्रथ इत्यस्त्रतः कथा राधाम राधाम सखायः सखायस्तोमं स्तोमं मित्रस्य अर्यम्णः अर्यम्ण इत्यर्यम्णः महिप्सराः प्सरो वरुणस्येति वरुणस्य मावाः वोद्धन्तं धन्तं मा शपन्तं तं प्रतिवोचे वोचे देवयन्तमिति देवयन्तं सोम्नैरत इद्वाह व आविवासे विवास इति विवासे चतुरश्चित् चिद्ददमानात् बिभीयादानिधातोः आनिधातोः निधातोरिति निधातोः न दुरुक्ताय स्पृहयेत् दुरुक्तायेति दोः उक्ताय स्पृहयेदिति स्पृहयेत् ओम कानादादि समस्त शास्त्राणि ग्रहकारांगजं शोभिते सोढाब्जोपमपाणिपादरुचिरे सुज्ञानदीपाश्रये येनाक्षी मणिसद्गुणारिणि विधि प्राणप्रिये सादरं वीणानादिरसानुमोदिने यजुर्वेदं दमाकर्णयः यजुर्वेदपारायण
ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ತೇನ ಸೋಸ್ಯಾಭೀಷ್ಟಃ ಪ್ರೀತಃ ಯತ್ಸಭಾಯಾಂ ವಿಜಯಂತೆ ತೇನ ಸೋಸ್ಯಾಭೀಷ್ಟಃ ಪ್ರೀತಃ ಯದಾವಸಥೇನ್ನಗುಂ ಹರಂತಿ ತೇನ ಸೋಸ್ಯಾಭೀಷ್ಟಃ ಪ್ರೀತಃ ತಥಾ ಅಸ್ಯ ಸರ್ವೇ ಪ್ರೀತಾ ಅಭೀಷ್ಟಾ ಆಧೀಯಂತೆ ಪ್ರವಸಥಮೇಷ್ಯನ್ನೇವಮುಪತಿಷ್ಠೇತೈಕಮೇಕಂ ಯಥಾ ಬ್ರಾಹ್ಮಣಾಯ ಗೃಹೇ ವಾಸಿನೇ ಪರಿಧಾಯ ಗೃಹಾನೇತಿ ತಾದೃಗೇವ ತತ್ ಪುನರಾಗತ್ಯೋಪತಿಷ್ಠತೆ ಸಾ ಭಾಗೇಯಮೇವೈಷಾಂ ತತ್ ಸಾ ತತ ಊರ್ಧ್ವಾರೋಹತ್ ಸಾರೋಹಿಣ್ಯಭವತ್ ತದ್ರೋಹಿಣ್ಯೈ ರೋಹಿಣಿತ್ವಂ ರೋಹಿಣ್ಯಾಮಗ್ನಿಮಾದಧೀತ ಸ್ವ ಏವೈನೈಯೋ ನೌ ಪ್ರತಿಷ್ಠಿತಮಾಧತ್ತೆ ರುಧ್ನಾತ್ಯೇನೇನ. ಹರಿ ಓಂ. ಅಜರುದ್ರಾಚ ಸಕ್ರಮಕ್ಯದ ಜಯರಾರಾಧಿತೆ ದೇವತೆ ಗಜಹ ನೀಡಿದ ಕುಂಕುಮಾಂಬುಜಪಧೆ ಗೌರೇ ರಮಾ ಸನ್ನುಧೆ ನಿಜಧಾಸಾರಥಿ ಹರೇ ಸುಧಾಂಶ ಮುಕುಟೆ ನೇತ್ರತ್ರೇ ಸಾದರಂ ತ್ರಿಜಗದ್ಭಾವನೆ ಸಾಮವೇದ ಮಧುರಂ ದೇವಿ ತ್ವಮಾಕರ್ಣಯ. ಸಾಮವೇದ ಪಾರಾಯಣ. सरस्वती वाजेभिर्वाजिनीवती यज्ञं वष्टु धिया वसुः. पावकानायीया सरस्वती शृणोतु शर्णोतु वाक् वाक्सामयितु सामयितु वाक् वाग्रमता रम तु वा औह वा मायि मायि मायि. ओम देवी त्वामहमाश्रयामि सततं दीनत्वविच्चित्तये सर्वहम्नाय पुराणशास्त्रपटले स्वारस्य बोधाय च वाग्देवे प्रतिभादेवी क्रमशप्राकल्पयते सादरं वाक्सिद्ध्यर्थाद्रवण श्रुतिमिमहां वाणी त्वमाकर्णय. अदरोयुधपरे ओम दोषोगाय बृहद्गाय दिमध्ये आथर्वणस्तु हि देवं सावितारं
तमुष्टु हि यो अन्तःसिन्धौ सूनुः सत्यस्य युवान्नमद्रोघवाचं सुसेवं सखाः नो देवः सविता सा वृषदमृतानि भूरि उभे सुष्टुते सुगातावे ये त्रिसप्ताः पारयन्ति विश्वाः रूपाणि विभ्रातः वाचस्पतिर्बला तेषां तन्वो अद्य दधातु मे पुनरेहि वाचस्पते देवेन मनसा सह वसोस्पते निरामयमय्येवास्तु मयि श्रुतम् उपाहूतो वाचस्पतिरुपास्मान् वाचस्पतिर्हुयतां संश्रुतेन गमे महिमा श्रुतेन विराधिसि। ये देवदेवोतमे देवता सार्वभौमे अखिलांडकोटि ब्रह्मांडनायिके उपनिषद सेवा प्रिये उपनिषद सेवाम् अवधारय। आप्यायन्तु ममाङ्गानि वाक्प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदम् आहं ब्रह्म निराकुर्यान् मा ब्रह्म निराकरोत् निराकरणमस्तु निराकरणं मे अस्तु तदात्मनिरतेय उपनिषत्सु धर्मास्ते मयि सन्तु ओम शान्ति शान्ति शान्तिः। ओम ये देवदेवोतमे देवता सार्वभौमे अखिलांडकोटि ब्रह्मांडनायिके शास्त्र सेवा प्रिये शास्त्र सेवाम् अवधारय। श्री गुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। व्याकरणशास्त्रे हल्ङ्याभ्यो दीर्घात् सुतिस्य प्रोक्तं हलु इति सूत्रं वर्तते। हल्ङ्याभ्यः दीर्घात् सुतिसि अप्रोक्तं हल् इति पदच्छेदः। हलन्ता एव परलोकगतस्य बन्धुः अर्थाः निपुणैरपि सेव्यमानाः नैवाप्तभावमुपयान्ति न च स्थिरत्वं वीणापुस्तकमौक्तिकाक्षवलयैः संशोऽपि हस्ताम्भुजा वेणीबन्धलसत्सुगन्धिकुसुमाकृष्टद्विरेपावलिः वाणी निर्जितकोकिलध्वनिसखी वृन्दैः सदा पूजितां वाणी मद्वदनाम्बुजे निवसतु स्वानन्दसन्धायिनी श्रियःकान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। ओम स्वस्ति। ये देवदेवोतमे देवता सार्वभौमे अखिलांडकोटि ब्रह्मांडनायिके पंचांग श्रवण प्रिये पंचांग श्रवणम् अवधारय। ओम वागीशात्या सुमनतः सर्वार्थानामुपप्रवे यं नत्वा कृतकृत्यास्युः तं नमामि गजाननम् अचिन्त्याप्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधारमूर्तये ब्रह्मणे नमः। शारदा शारदाम्भोजवदना वदनाम्भुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात् या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। अज्ञानां जाह्नवीतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये विद्याविनयसम्पन्नं वीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विधुशेखरभारतीम्। ओम स्वस्ति मंत्रात्तागसत्यागसबलागसन्त्विते भवन्तो महान्तः प्रार्थयन्तु। अनेन शरणवरात्रेय चंडिका पुरश्चरणा स्मृति स्मृति पुराणे इतिहास प्रपठना गीतवादित्र्य स्वरमाधुर्य मंत्रकोश मंजुल निनाद विविधोत्सव ब्राह्मण सुवासिनी संतर्पण दीपाराधन छत्रचामरातुपचारेण भगवती सर्वात्मिका महाकाली महालक्ष्मी महासरस्वत्यात्मिका अखिलांडकोटि ब्रह्मांड नायिक श्रीचक्रराजाधिष्ठित श्रीराजराजेश्वरी श्री शारदांबा सुप्रेधा सुप्रसन्न वरदा भूत्वा आचेदिमाचलांतर्वर्ति समस्तास्तिक महाजनानां
ब्राह्मणानां ब्रह्मक्षत्रविशूद्रादीनां सैव वैष्णवशाक्तगापालिकाणपत्यादि अन्यधमा सन्मधाभीष्टजेधसां क्षेमस्थैर्यवीर्यविजयाभ्युदया आयुरारोग्यादि अष्टैश्वर्यप्रदा भूयादिति सर्वे महाजनाः अनुदिनं प्रार्थयन्तु। यंच देवी क्षामढाम्रभौमान्तरक्षादि महोद्बाधभव्यनिवृत्तिद्वारा सर्वेषां भक्तमहाजनानां सदा अभयप्रदा सकलकल्याणप्रदा सन्तोषप्रदा भूयादिति भवन्तो अभ्यर्थयन्तु। एतन्नगरवास्तव्याः सर्वे महाजनाः निरोगाः निरुपत्रवाः निर्मश्चराश्च भूत्वा परस्परस्नेहशीलाः दानशीलाः गुरुभक्तियुक्ताः शक्तियुक्ताः स्वस्वे धर्मेषु श्रद्धावन्तो निष्ठावन्तश्च भूयास्त्रिति भवन्तो अभ्यर्थयन्तु। एतद्राजजाजघाः प्रजापतिनिधयो गुणनिधयः महादियः स्वस्वे विभागेषु निधरां चतुराः प्रजारञ्जनपराः धीमन्तो नीतिवन्तः कीर्तिवन्तः शान्तिमन्तश्च भगवती प्रसादादु सम्भवन्त्विति महान्तो भगवतीं श्रीं शारदां भां भूयो भूयोऽभ्यर्थयन्तु। सर्वे जना सुखिनो भवन्तु समस्तसन्मङ्गलानि भवन्तु। शाकार करुणापुरारिवृत स्वीकारकार्योदये नैकाकार निशांकार ललिते लोकाधिक प्राभवे मोहाद्यान विवाक्विनो विदधे लोकोपकारोत्सुख राघा शारद चंद्र सुंदर मुगेश शारदे पागी मां संगीत सेवा। सरस्वती वागीश्वरी वाणी सरस्वती वागीश्वरी अयकी वनज भवुसती वागीश्वरी वाणी सरस्वती वरदायकी वनज भवुसती वागीश्वरी। रागलय भव रागलय भव रक्ति भक्तियुत रागलय भव रक्ति भक्तियुत रागलय भव रक्ति भक्तियुत रंजलुगान निलये सदये रंजलुगान निलये सदये वागीश्वरी वाणी सरस्वती वरदायकी वनज भवुसती वागीश्वरी। नीवे जीवशक्ति नीवे ज्ञानमूर्ति नीवे जगत्साक्षी नीरजादलाक्षी नीवे जीवशक्ति नीवे ज्ञानमूर्ति नीवे जगत्साक्षी नीरजादलाक्षी भावमूतो नन्नु भावमूतो नन्नु पालु पगल भावमूतो नन्नु पालु पगल देवी हरिकेश आदिनूते मंगल देवी हरिकेश आदिनूते मंगलवागीश्वरी वाणी सरस्वती वरदायकी वनज भवुसती वागीश्वरी।
करुणासारविधुनीतार्थजनदासम्पन्महावग्रहे करधिप्रादुररत्नगङ्गणरुसे प्राग्भारगर्पीकृते स्वर्णारे परिसर्यमाणपदभिः साम्राजसिंहासने वरदेवेषु सर्ववाद्यनिदं सर्वप्रदे सादरं निगमान्तकान्तसीमन्तमौदिघाभरणे अगणितकोटिब्रह्माण्डमण्डलाभरणे सर्ववाद्यसेवा मेलम्